महीमूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतम् आकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे श्री गुरुभ्यो नमः। वंदे संस्कृतमातरम्। सर्वेभ्यः नमस्काराः। शुभ सायम्। एतावत् पर्यन्तं महाराजः अग्निमित्रः विदूषकेन सह प्रमदवनम् आगतः अस्ति। धारिणी देवी जयसेनया सन्देशं प्रेषितवती। अशोकवनस्य शोभां सौन्दर्यं द्रष्टुं महाराजः अपि तत्र आगतवान् अस्ति। अनन्तरं तत्रैव धारिणी परिजनैः सह अस्ति। मालविका अपि अस्ति तत्र। सालङ्कृता मालविका, अशोकः सालङ्कृतः। एवम् अस्मिन् सन्दर्भे धारिण्याः पार्श्वे सालङ्कृता अतीव सुन्दरी दृश्यते मालविका। तां पश्यति। विदूषकः अपि तस्याः सौन्दर्यं प्रशंसां करोति। महाराजस्य मनसि अतीव मनसः कष्टं भवति, यतः सन्निधिवियोगः अत्यन्त सामीप्यम् अस्ति, किन्तु अतीव दूरे अपि अस्ति, यतः मध्ये धारिणी अस्ति। सः स्वस्य दशां वर्णयति। कथम् इति पश्यामः। क्षम्यताम्। तत्र यूट्यूब लाइव मया कर्तुं न शक्तं। भवती एव ट्रै करोतु। राइट साइड 3 डॉट्स करोमि। एकक्षणं। न मम अस्ति वा? तत्र अन्यत् किमपि आगच्छति। पश्यामि। लैव् आन् यूट्यूब् इति अस्ति। करोतु करोतु। किन्तु एतत् अकौण्ट् सैन् इन् एवं पृच्छति। अस्तु, किञ्चित् पश्यामि। क्षम्यताम्। किन्तु मम तस्य एतद् अकौण्ट् न आगच्छति खलु। मां होस्ट् करोति वा? तथा करोमि। तदेव वरम् इति मन्ये।
एतत् पैनलिस्ट् खलु? एवं कृतवती। भवती प्रचलतु। क्षम्यताम्। तदेव पुनः एतस्य आरम्भं कर्तुं। कस्य? ಇದು ಇದಾಕೊಂಡಿಲ್ವೇ? ಸ್ನಾಟ್ ಅದ ಮಾಡಿದೆ. ಇದಾ? Three, four. Wow. Wow, wow, wow. Debunk. Anyone? Yeah, okay. No. I have a lot of other luck. Same here. Ram Ram. Ram Ram Ram. Mahodaya.
क्षम्यतां तान्त्रिक समस्या मम हस्ते नास्ति। अस्तु इदानीं पश्यामः। महाराजः विदूषकेन सह प्रमदवनम् आगतः अस्ति। तत्र धारिणी परिजनैः सह सापि आगतवती अस्ति। अशोकवृक्षः अलङ्कृतः अस्ति सम्मानं स्वीकर्तुं। मालविका अपि सालङ्कृता अस्ति। महाराजस्य मनसि बहु कष्टं भवति यतः अतीव समीपे मालविका स्थिता अस्ति, किन्तु मध्ये धारिणी अस्ति। अतः यद्यपि सः मालविकया सह सम्भाषणं कर्तुं वा किमपि इच्छति तत्सर्वं न शक्यते इति तस्य मनसि खेदः अस्ति। सः स्वस्य अवस्थाम् एवं वर्णयति। अग्रे पश्यामः। कष्टं खलु सन्निधिवियोगो मम अद्य इति वदति। सन्निधिवियोगः, सः सन्निधौ एव अस्ति, मालविकायाः सन्निधौ एव अस्ति, तथापि वियोगः दूरे अस्ति इति वदति। अहं रथाङ्गनामेव प्रिया सहचरीव मे अननुज्ञातसम्पर्का धारिणी रजनीवनौ। अहं रथाङ्गनामा इव प्रिया सहचरी इव मे अननुज्ञातसम्पर्का धारिणी रजनी इव नौ इति वदति। अहं प्रथमपदम् अहं रथाङ्गनामा इव मे प्रिया सहचरी इव नौ अननुज्ञातसम्पर्का धारिणी रजनी इव। पुनरेकवारं वदामि। अहं रथाङ्गनामा इव मे प्रिया सहचरी इव नौ अननुज्ञातसम्पर्का धारिणी रजनी इव। सो अत्र सः वदति तस्य मनसि स्वस्य दशां चक्रवाक इस् अ बर्ड एंड एतत् वयं कविसमय इति वदामः। Very typical of Sanskrit literature. So the king compares himself to the Chakravaka bird and Malavika to the Chakravaki bird, and they are in the presence of Dharini. So he says, so there is a speciality about this Chakravaka bird. These birds are always seen together, and during daytime, they are seen together, and they are described as the highest type of conjugal affection. But it is believed that at night they are separated owing to an inevitable curse of fate. So here, that means atra and this Chakravaka, even in Ramayana and almost in all Sanskrita kavyas, mention about this Chakravaka is invariably we see this in Ramayana Sundarakanda. When Hanuman sees yada saha Ashokavane Sitam pashyati tada saha manasi evam chintayati katham drishyate Sita iti himahata naliniva nashta shobha vyasana paramparaya nipidyamana sahachara rahiteva Chakravaki. सहचर रहिता इव चक्रवाकी यथा चक्रवाकं विना अस्ति जनकसुता कृपणां दशा प्रपन्ना इति सः चिन्तयति। महाभारतेपि चक्रवाकस्य उल्लेखः अस्ति। अनन्तरं भगवत्पादैः आदिशङ्करैः शिवानन्दलहर्यां कोकः कोकनदप्रियं प्रतिदिनं सः बहूनां पक्षिणाम् उल्लेखं कृत्वा हंसः यथा पद्मवनं चातक यथा नीलाम्बुदं वाञ्छति चक्रवाकः यथा चक्रवाक्याः
सम्पर्कं वाञ्छति तथैव मम चेतः भवत् पदाम्बुजयुगं पादकमलं वाञ्छति इति सः वदति। गीतायामपि अस्ति। अनन्तरम् अभिज्ञानशाकुन्तले अपि कालिदासः एव तत्रापि अनसूया आगत्य शाकुन्तलां स्मारयति। आमन्त्रयस्व प्रियसहचरं चक्रवाकवधू उपस्थिता रजनीति। इदानीं रात्रिः भविष्यति, भवतः सहचरम् इदानीमेव आमन्त्रयस्व इत्युक्ते आह्वय इति वदति। अत्र अहं रथाङ्गनामा इव महाराजः वदति। अहं कथम् अस्मि? इदानीम् अत्र प्रमदवने अस्मि, धारिणी देवी अस्ति, तस्याः पार्श्वे मालविका अस्ति। मम तथा मालविका तस्याः कीदृशी स्थितिः अस्ति इति वदति। अहं रथाङ्गनामा इव, रथाङ्ग चक्रस्य अङ्गः, रथस्य अङ्गं चक्रं भवति, तस्य चक्रवाकपक्षिणः रथाङ्ग इत्यपि नाम अस्ति। अहम् इत्युक्ते महाराजः वदति रथाङ्गनामा इव, अहं चक्रवाकपक्षिः इव अस्मि। मे प्रिया, एषा मम प्रिया, अतीव प्रिया मालविका सहचरी इव, चक्रवाकी इव अस्ति, मम सहचरी चक्रवाकी इव अस्ति। नौ आवयोः अननुज्ञात सम्पर्क, यया आवयोः सम्पर्कः न अननुज्ञातः, इस् नाट् पर्मिटेड्, अनुमतिः, ययोः सम्पर्कस्य अनुमतिः नास्ति, तादृशी धारिणी। रजनी इव, रात्रिः इव, आवयोः मध्ये सा भित्तिः इव अथवा जवनिका इव अस्ति इति स्वस्य दशां वर्णयति। ततः प्रविशति कञ्चुकी, सः आगच्छति कञ्चुकी, मौद्गल्यः इति तस्य नाम। जयतु जयतु देवः, अमात्यो विज्ञापयति। अत्र इतः पुनः राजतन्त्रविषये किं किं, परिव्राजिकायाः कथा, मालविकायाः कथा, कथं, यतः कालिदासः यद् आरब्धं तस्य पुनः समाप्तिमपि इच्छति। अतः परिव्राजिका का, मालविका का, कथं मालविका अत्र अन्तःपुरं प्रविष्टा, पुनः परिव्राजिका अपि किमर्थं तथा सन्यासीरूपेण अत्र अस्ति, एतत् सर्वं वक्तुम् इच्छति। तदर्थम् अत्र संविधानकौशलं, तत्र कथावस्तुनः किञ्चित् तत्र सर्वम् एक सूत्रेण बध्नातुम् इच्छति सः। अतः कञ्चुक्याः प्रवेशः भवति, कञ्चुकेः प्रवेशः भवति, क्षम्यताम्। जयतु जयतु देवः, अमात्यो विज्ञापयति, सः अमात्यस्य वार्ताम् आनीतवान् अस्ति। तस्मिन् विदर्भविषयोपायने द्वे शिल्पिदारिके मार्गपरिश्रमात् अलसशरीरे इति कृत्वा न प्रवेशिते, सम्प्रति देवोपस्थानयोग्ये, तदाज्ञां देवो दातुम् अर्हति इति। अमात्यः विज्ञापयति। किमिति विज्ञापयति? तस्मिन् विदर्भविषयोपायने, विदर्भः विदर्भराजः इति, विदर्भविषयोपायने उपायनं प्रेषितवान् माधवसेनः, बन्धनात् मोचितवान्। अतः सः अतीव सन्तुष्टः, अग्निमित्रं कृतज्ञतापूर्वकम् उपायनानि प्रेषितवान्। तेषु उपायनेषु द्वे शिल्पिदारिके, शिल्पिदारिके इत्युक्ते सः बहूनि अमूल्यवस्तूनि, कनकं, नाण्यानि, प्रायः अश्वाः, एवं बहु प्रेषितवान्। तेषां मध्ये एवं ये कलाभिज्ञाः ताः अपि प्रेषितवान्। तासु द्वे शिल्पिदारिके, शिल्पिदारिके इत्युक्ते ये शिल्पी इत्युक्ते कलानिपुणाः, द्वे तादृशे। मार्गपरिश्रमात् अलसशरीरे, ते बहु दूरप्रयाणं कृतवत्यौ, अतः मार्गपरिश्रमात् अलसशरीरे, तेषाम् आलस्यं, परिश्रमात् आलस्यमासीत् शरीरे, अतः इति कृत्वा न प्रवेशिते।
प्रायः एतद् अनन्तरदिने पूर्वस्मिन् दिने एतत् सर्वं जातं, किन्तु तद्दिने एतयोः प्रवेशः न जातः। अतः मार्गपरिश्रमात् अलसशरीरे इति कृत्वा न प्रवेशिते। They were not brought to you because they were too tired. सम्प्रति देवोपस्थानयोगे, इदानीं महाराजस्य सेवायां ते योग्ये, तेषां स्वास्थ्यमपि सम्यक् अस्ति, महाराजं सेवितुम् इच्छतः द्वावपि द्वे अपि तदाज्ञां देवो दातुम् अर्हति। अतः महाराजस्य आज्ञा सः इच्छति, अनुमतिम् इच्छति। प्रवेशयते, महाराजः वदति अस्तु अनुमतिः अस्ति। यदा ज्ञापयति देवः इति निष्क्रम्य ताभ्यां सह पुनः प्रविश्य इत इतो भवत्यो, तयोः मार्गं प्रदर्शयति इत इतः इति। तत्र प्रथमा कलाभिज्ञा, द्वितीया कलाभिज्ञा। सा वदति जनान्तिकम् इत्युक्ते तस्याः मनसि राजसभां प्रविश्य कदाचित् भवति खलु केषुचित् स्थलेषु यदा प्रविशामः मनसि सन्तोषः भवति, कुत्रचित् खेदः भवति। तत् किमर्थम् इति न जानीमः। प्रायः पूर्वभावी किमपि पूर्वभाविनीं घटनां प्रायः वदति इव। अतः एषा वदति, प्रथमा वदति हला रजनिके, अन्य द्वितीयायाः नाम रजनिका, प्रथमायाः नाम ज्योत्स्निका इति। अतः ज्योत्स्निका वदति हला रजनिके अपूर्वमिदं राजकुलं प्रविशन्त्याः प्रसीदति मे अभ्यन्तरगत आत्मा। सा अन्याम् उद्दिश्य वदति, हला इति सख्यः परस्पर संबोधनं भवति। रजनिके अपूर्वमिदं राजकुलम्, अपूर्वमिदम्, इदम् इत्युक्ते मम मानसिक स्थितिः, पूर्वं मया एतादृश स्थितिः न अनुभूता। अपूर्वमिदं राजकुलं प्रविशन्त्याः प्रसीदति मे अभ्यन्तरगत आत्मा। सा वदति राजकुलम् इत्युक्ते अत्र सा एवं वदति, राजकुलम् इत्युक्ते राजप्रासादम् अहं प्रविशन्ती अस्मि। यथा मम प्रवेशः अत्र भवति, अभ्यन्तरगत आत्मा इत्युक्ते मम मनः प्रसीदति, किमपि अनिर्वचनीय आनन्दम् अनुभवति। द्वितीया वदति हञ्जे ज्योत्स्निके ममापि एवमेव। सा वदति द्वे अपि एवमेव अनुभवं प्राप्नुतः ज्योत्स्निके, ममापि अहमपि एवमेव किमपि वक्तुं न पारयामि, तादृशीं स्थितिम् अहमपि सन्तोषकरीं स्थितिं प्राप्तवती इति वदति। अस्ति खल्वेष लोकवाद, लोकवाद इट्स् अ पॉपुलर सेयिंग, लोकोक्तिः। एतत् इफ यू वांट यू कैन पुट इट इन इन्वर्टेड कॉमर्स, आगामि सुखं वा दुःखं वा हृदय समवस्था कथयति इति। आगामि अग्रे भविष्यति काले सुखं वा दुःखं वा यदपि भवतु, हृदय समवस्था एव तत् कथयति। इत्युक्ते सन्तोषकरी वार्ता अस्ति चेदपि मनसः उल्लासः भवति। यदि किमपि दुर्घटना जायमाना अस्ति तदापि किञ्चित् शकुनानि भवन्ति, दक्षिणनेत्रस्फुरणं भवति, तथा नो चेत् सन्तोषकरः अस्ति चेत् स्त्रीणां वामनेत्रस्य स्फुरणम् एवमेव भवन्ति। अतः आगामि सुखं वा दुःखं वा हृदय समवस्था कथयति इति। एतद् सत्यमेव अस्ति खलु एष लोकवादः। अतः आवयोः मनसि या भावना अस्ति, प्रायः तत् किमपि उत्तम वार्ता कथनाय एव स्यात् इति ते चिन्तयतः। सत्यम् इदानीम् आवयोः भवतु इत्युक्ते यः सन्तोषः आवयोः अनुभूतः तत् सत्यमेव आवयोः भवतु इति सा तथा आशयं करोति। कञ्चुकी वदति एष देव्या सह देवः तिष्ठति, एषः
देव्या सह देवः तिष्ठति इत्युक्ते परिचयं करोति। अत्र पश्यता अत्र पश्यन्तु देव्या सह देवः इत्युक्ते महाराजस्य परिचयं करोति। तावदुपसर्पतां भवत्यो समीपं गच्छताम् इति वदति। उभे उपसर्पतः मालविका परिव्राजिका च चेट्यौ दृष्ट्वा परस्परम् अवलोकयतः। एतद् अस्माकं प्रेक्षकवर्गस्य एतावत्पर्यन्तं कदापि मालविकायाः तथा परिव्राजिकायाः परस्पर परिचयः अस्ति इति किञ्चिदपि सङ्केतः वा किमपि सूचनापि न दत्ता। इदानीं चेट्यौ दृष्ट्वा परस्परम् अवलोकयतः। एतदेव प्रथमवारं तयोः पूर्वसम्बन्धः अस्ति इति सङ्केतः अथवा सूचना दीयते। ते दृष्ट्वा परस्परं मुखं पश्यतः। उभे चेट्यौ प्रणिपत्य नमस्कारं कृत्वा जयतु भर्ता जयतु भट्टिनी उभावपि, अतः द्विवारम् अस्ति। जयतु भर्ता जयतु भट्टिनी इति देवीं धारिणीं तथा महाराजं नमस्कुरुतः। राजा स्वागतम् इतो निषीदतम् आसनं दर्शयति। उपविशतु इति प्रत्येकम् उपविशताम् उपविष्टे द्वे अपि उपविष्टे। कञ्चुकी शिल्पिदारिके इति परिचयं कारितवान् खलु। अतः महाराजः पृच्छति कस्यां कलायाम् अभियोगो भवत्योः। अभियोग इत्युक्ते शिक्षणम् इति। कस्यां कलायां शिक्षिते इति पृच्छति। भवत्योः इति गौरवपूर्वकं पृच्छति। यतः माधवसेनेन उपायनीकृते। अतः कस्यां कलायाम् अभियोगो भवत्योः। In which art have you been trained or instructed? सङ्गीतकेभ्यन्तरे स्वः। ते वदतः अस्माकं वयं तु सङ्गीतकम् इत्युक्ते तत्र नाट्यमपि अन्तर्भवति। वयं लब्धशिक्षे अथवा निपुणे स्वः इति वदतः। तदा महाराजः वदति देवी गृह्यताम् अनयोः अन्यतरा। यतः इदानीं पूर्वं मालविका कथम् अन्तःपुरं प्रविष्टवती इति किञ्चित् स्मरामः। वीरसेनेन सा अन्तःपुरम् आनीता। तदा सापि कलाभिज्ञा इति मत्वा धारिणी मालविकां स्वस्याः समीपे स्थापितवती अन्तःपुरे। अनन्तरं तस्याः शिक्षणमपि दापितवती। अतः महाराजः पृच्छति देवी गृह्यताम् अनयोः अन्यतरा। These artists, they are not treated like servants, like in between. They are neither परिजनेषु एकापि न भवति, सखीवत् अपि न भवति. They will have a separate status. अतः राजा पृच्छति देवी गृह्यताम् अनयोः अन्यतरा। द्वे स्तः कां भवती इच्छति। गृह्यताम् एकाम् इति वदति। अन्यतरा एकां चयनं करोतु इति महाराजः वदति। तदा देवी किं वदति मालविके इतः प्रेक्षस्व कतरा सङ्गीतसखी रोचते। धारिणी तु इदानीं मालविकायाः विषये अतीव प्रसन्ना अस्ति। अनन्तरं सा तु नाट्ये निपुणा, सङ्गीते गीतगायने निपुणा। अतः प्रथमं सा मालविकाम् एव प्रष्टुम् इच्छति। यतः अभिलाषपूरणं करोमि इति उक्तवती खलु। अशोकः पञ्चरात्रेषु पुष्पं दर्शयति चेत् अभिलाषपूरणं करोमि इति प्रतिवचनं दत्तवती। अतः प्रथमं मालविकां पृच्छति मालविके इतः प्रेक्षस्व कतरा सङ्गीतसखी रोचते। एतयोः मध्ये कां भवती इच्छति। भवती एव प्रथमं चयनं करोतु। यू बी द फर्स्ट वन टू सेलेक्ट एवं वदति। तदा उभे मालविकां दृष्ट्वा अहो भर्तृदारिका। भर्तृदारिका इत्युक्ते प्रिन्सेस्, राजकुमारी इति।
अहो भर्तृदारिका अस्माकं राजकुमारी इति तथा भर्तृदारिका भर्ता महाराजः तस्य पुत्री प्रणिपत्य तया बाष्पं विसृजतः उभे अपि ते उभयोः आनन्दबाष्पाः यतः एतावत् पर्यन्तं मालविका जीविता अस्ति वा न वा किमपि ते न ज्ञायेते अतः बाष्पं विसृजतः सर्वे सविस्मयम् आलोकयन्ति सर्वेषां किम् एतद् एतयोः प्रवेशः जातः मालविकायाः परिचयः अस्ति एतयोः किम् एतत् इति सर्वे आश्चर्यचकिताः राजा वदति के भवत्यो का च इयं ज्योत्स्निकां तथा अन्या का रजनिकां पृच्छति के भवत्यो परिचयं वदतां का च इयम् इयम् इत्युक्ते मालविकाम् उद्दिश्य पृच्छति इयं का मालविका का इति प्रथमा वदति देवा इयम् आवयोः भर्तृदारिका एषा मालविका आवयोः उभयोः अपि स्वामिनी अस्ति भर्तृदारिका राजकुमारी राजपुत्री अस्ति कथमिव इति कारणं पृच्छति कथम् इति शृणोतु भर्ता योऽसौ भर्त्रा विजयदण्डैर्विदर्भनाथं वशीकृत्य बन्धनात् मोचितः कुमारो माधवसेनो नाम तस्य इयं कनीयसी भगिनी मालविका नाम ते वदतः शृणोतु भर्ता अग्रे कथयतः योऽसौ यः असौ यः इत्युक्ते माधवसेनम् उद्दिश्य यः असौ भर्त्रा विजयदण्डैः विदर्भनाथं वशीकृत्य बन्धनात् मोचितः यः भर्त्रा इत्युक्ते एतद् वाक्यं कर्मणि प्रयोगे अस्ति भर्त्रा अग्निमित्रेण विजयदण्डैः इत्युक्ते सेनाम् उपयुज्य सेनाभिः विदर्भनाथं वशीकृत्य विदर्भनाथः इत्युक्ते यज्ञसेनः तस्य स्ववशे कृत्वा वशीकृत्य बन्धनात् मोचितः कुमारः माधवसेनः राजकुमारः यः बन्धने आसीत् यज्ञसेनस्य बन्धने सः अपि भवता मोचितः तस्य इयं कनीयसी भगिनी कनीयसी इत्युक्ते अनुजा इति अग्रजा न कनीयसी भगिनी मालविका नाम एषा का इति चिन्तयति भवान् एषा तु माधवसेनस्य अनुजा यं माधवसेनं भवान् सेनाभिः यज्ञसेनस्य बन्धने यः आसीत् बन्धनात् मोचयित्वा अनन्तरं यज्ञसेनं वशीकृतवान् तस्य माधवसेनस्य अनुजा एषा एतस्याः नाम मालविका इति ते तस्याः परिचयं कारयतः तदा धारिण्याः बहु दुःखं भवति अहो राजदारिका इयं राजदारिकेयं सन्धिः अस्ति अत्रापि तस्याः मनसि बहु खेदः भवति अहम् अज्ञानेन किमपि अपराधं कृतवती खलु इति अहो राजदारिकेयं चन्दनं खलु मया पादुका परिभोगेन दूषितं चन्दनं श्रीगन्ध चन्दनस्य काष्ठं सुरभिचन्दनस्य यत् परिमलार्थं तस्य उपयोगं कुर्मः पादुकात्वेन उपयोगः इत्युक्ते अत्यन्तं गर्ह्यः अपराधः कृतः तस्याः मूल्यम् एवम् अतीव एतत् अपमानकरं कार्यं कृतं मया इति तस्य अर्थः चन्दनं खलु मया पादुका परिभोगेन दूषितम् इत्युक्ते I have used sandalwood for slippers for the footwear इत्युक्ते तस्या तां परिजनेषु एका इति तथा दृष्टवती तथा अहं भावितवती किन्तु एषा तु राजपुत्री इति तस्याः मनसि एवं खेदः भवति तदा राजा अथ अत्र भवति कथम् इव इत्थं भूता
अथ and then अत्र भवति इत्युक्ते मालविका कथमिव कथम् इव इत्थं भूता एताम् अवस्थां कथं गता इति पृच्छति मालविका तदा निश्वस्य आत्मगतं सा किमपि न वदति महाराजम् उद्दिश्य किमपि न वदति मनसि एव चिन्तयति विधेः नियोगेन इत्युक्ते विधि विलासः विधेः नियोगेन इत्युक्ते तस्य विधेः कार्यं the decree of fate एवं तदा द्वितीया वदति भर्ता शृणोतु दायाद वशं गते गत इत्युक्ते गते एव तत्र दायाद वशं गते आवयोः भर्तृदारके माधवसेने तस्याम् अमात्येन आर्यसुमतिना अस्मादृशं परिजनम् उञ्झित्वा गूढम् अपनीता एषा पुनरेकवारं पठामि दायादवशं गते आवयोर्भर्तृदारके माधवसेने तस्यामात्येनार्यसुमतिनास्मादृशं परिजनमुञ्झित्वा गूढम् अपनीतैषा पुनः सर्वं वृत्तान्तं यत् ते जानीतः तत् कथयतः शृणोतु दायादवशं गते दायादः कः यज्ञसेनः तस्य वशं गतः माधवसेनः आवयोः दारके माधवसेने सती सप्तमी प्रयोगे अस्ति as our master Madhavasena was captured or imprisoned by Yajnasena tasyam amatyena aryasumatina माधवसेनस्य तस्य अमात्येन इत्युक्ते माधवसेनस्य अमात्येन आर्यसुमतिना तस्य नाम सुमति इति सुमतिः इति आर्य इत्युक्ते पूज्यः इति मन्त्री प्रधानमन्त्री आसीत् अतः आर्यसुमतिना अस्मादृशं परिजनम् उञ्झित्वा तत्र यदा एतादृशघटनाः सम्भवन्ति प्रथमं तत्र स्तरानुगुणम् according to their ranks now the priority was to save Malavika as the prince was as the king of course Madhavasena was the king there as he was imprisoned by his cousin brother Yajnasena now Malavika was to be saved protected ataha परिजनम अस्मादृशं परिजनम् उञ्झित्वा people like us इत्युक्ते दासी रूपम् अस्मादृशम् इत्युक्ते अस्मादृश दासी रूपं परिजनम् उञ्झित्वा त्यक्त्वा गूढम् अपनीता एषा गूढम् इत्युक्ते गुप्तरूपेण अपनीता इत्युक्ते तस्याः मानप्राणयोः रक्षणार्थं सा तस्मात् प्रदेशात् अन्यत्र नीता अपनीता इति राजा श्रुतपूर्वं मया एतत् ततस्ततः एतत् कदा श्रुतवान् सः प्रथमाङ्के वाहतकः आगच्छति सः एकः सन्देशं पठति एकः तत्र किम् आसीत् यज्ञसेनम् अग्निमित्रः सन्देशं प्रेषितवान् आसीत् माधवसेनः मुच्यताम् इति तस्य उत्तररूपेण सः यज्ञसेनः प्रेषितवान् आसीत् मध्यस्थः भवतु एतद् अवयोः परस्पर कलहः अतः एषा माधवसेनस्य आक्रमणकारैः ते आक्रान्ताः सर्वे विदिशां प्रति आगच्छन्ति स्म तदा तस्य अनुजा नष्टा तस्मिन् आक्रमणकारैः यदा तत्र आक्रमणं सर्वं जातं सुमतेः अनुजा तथा राजपुत्री द्वे अपि नष्टे जाते इति तत्र उक्तमासीत् अतः श्रुतपूर्वं मया एतत् सर्वम् अहं जानामि एव ततस्ततः अनन्तरं किम् इति पृच्छति उभे एतावदेव अतः परं न जानीवः तयोः केवलम् एतावत् पर्यन्तं किं किं प्रवृत्तम् इति ज्ञानम् आसीत् अनन्तरं
सा सुमतेः अनुजा कुत्र गतवती, मालविकायाः किं जातं ते न जानीतः, अतः एतावदेव, अतः परं न जानीवः। अनन्तरं परिव्राजिका सा वदति, अतः परम् अहं मन्दभागिनी कथयिष्यामि। मन्दभागिनी इत्युक्ते अनलकी अथवा या दुर्भाग्यशालिनी अहं कथयिष्यामि। तदा तस्याः स्वरं श्रुत्वा उभे भर्तृदारिके आर्यायाः कौशिक्या इव स्वरयोगः श्रूयते। भर्तृदारिके एतदपि पूज्या इति सूचयितुं भर्तृदारिके इति मालविकायाः सम्बोधनं। भर्तृदारिके आर्यायाः कौशिक्या इव स्वरयोगः श्रूयते। स्वरयोगः इत्युक्ते अत्यन्त कौशिक्याः स्वरः इव, स्वरयोगः वेरी स्वरसङ्घटना, वेरी रिसेम्ब्लेन्स् टु दट् सुमति सिस्टर्स् वाइस्। एवं ते पृच्छतः। यतः सा इदानीं परिव्राजिका वेशे अस्ति, अतः केवलं स्वरेण तस्याः परिचयः। ननु सैव, ननु सा एव। यदा मालविकाम् उद्दिश्य ते पृच्छतः, सा निश्चयेन वदति, ननु सा एव, सत्यं सा परिव्राजिका सुमतेः अनुजा एव। उभे यतिवेशधारिण्यार्यकौशिकी दुःखेन विभाव्यते। यतिवेशधारिणी आर्यकौशिकी, कौशिकी इति तस्याः नाम, आर्या पूज्या, यतिवेशधारिणी अस्ति। इदानीं सन्यासिनी इव काषायवस्त्रं धृतवती, दुःखेन विभाव्यते, बहु कष्टेन अभिज्ञायते। एतस्याः परिचयं प्राप्तुं कष्टकरमेव, केवलं स्वरेण ज्ञायते। यतिवेशधारिणीम् एतां दृष्ट्वा किञ्चित् एषा एव इति वक्तुं कष्टम्। द्वे अपि आवां भगवतीं वन्दामहे, द्वे अपि अभिवादनं कुरुतः। स्वस्ति भवतीभ्यां, सा मङ्गलं भवतु इति आशिष अनुगृह्णाति। राजा महाराजस्य पुनः आश्चर्यं भवति, किं द्वे आगच्छतः अनन्तरं मालविकायाः एवं अभिज्ञानं जातं, पुनः इदानीं परिव्राजिकायाः कथम् आप्तवर्गोऽयं भवत्याः। सः चिन्तयति, चेटीद्वयम् अस्ति, मालविका अस्ति, परिव्राजिका अस्ति, सर्वासां कुटुम्बवत् परिवारवत् जातं खलु, कथम् एतत् एवं पृच्छति। एवमेतत् परिव्राजिका एवमिति वदति विदूषकः, तेन हि कथय इदानीम् अत्र भवत्या वृत्तान्तावशेषम्। तस्य कुतूहलः अधिकः जातः, सः अपि न जानाति। अत्र एकं स्मरन्तु, मालविकां महाराजः चित्रे दृष्टवान्, धारिण्याः तत् सपरिवार चित्रे सा आसीत्, तस्यां सः आसक्तः। तदर्थं विदूषकः सर्वम् एतत् सर्वं नाट्यस्पर्धां सः आयोजितवान्, किमपि मध्ये सः उपायं सर्वं कृतवान्। किन्तु सः अपि सत्यं मालविकायाः पूर्ववृत्तान्तं सः अपि न जानाति स्म। केवलं प्रियवयस्यः ताम् इच्छति, तस्य मम प्रियसुहृदिव तस्य प्रणयव्यवहारे मया साहाय्यं दातव्यम् इत्येव। अतः सः अपि कुतूहलेन पृच्छति, तेन हि कथय इदानीम् अत्र भवत्या वृत्तान्तावशेषम्। परिव्राजिका सवैक्लव्यं, वैक्लव्यम् इत्युक्ते अतीव दुःखं, बहु कष्टं तस्याः तद्, यतः पूर्वं तत्सर्वं प्रवृत्तम्, इदानीं तत् स्मृत्वा वक्तव्यम्, अतः सवैक्लव्यं, दुःखम् अनुभवन्ति। श्रूयतां तावत्। माधवसेन सचिवं सुमतिं ममाग्रजम् अवगच्छ। स्वस्याः परिचयं सा वदति। माधवसेन सचिवः कः?
आर्यसुमतिः माधवसेन सचिवं सुमतिं मम अग्रजम् अवगच्छ। एतत् अहं तस्य अनुजा इति कथनस्य द अदर् वे आफ् टेलिङ्ग् मां माधवसेन सचिवस्य सुमतेः मां माधवसेन सचिवं सुमतिं ममाग्रजं you think that Sumati is my brother or she is telling Sumati is my Arya Sumati is my brother, please know that I am his sister. उपलब्धं ततस्ततः अस्तु known इति उपलब्धम् इत्युक्ते ज्ञातं ततस्ततः स इमां तथागत भ्रातृकां मया सार्धम् अपवाह्य भवत् सम्बन्धापेक्षया पथिकसार्थं वैदिशागामिनम् अनुप्रविष्टः सः इत्युक्ते आर्यसुमतिः इमां तथागत भ्रातृकाम् इमाम् इत्युक्ते मालविकां तथागत भ्रातृकां तथागत इत्युक्ते तस्याः भ्राता बन्धनं प्राप्तवान् अतः इदानीं तस्याः रक्षणं करणीयम् इति तथागत भ्रातृकां मया सार्धं मया इत्युक्ते सा स्वस्याः आत्मानम् उद्दिश्य वदति अपवाह्य इत्युक्ते she has been sent away from that place maya sardham apavahya bhavat sambandhapeksaya madavasenah swasya anujam महाराजाय विवाहेन दातुम् इच्छति स्म भवत् सम्बन्धापेक्षया विवाहे युवयोः मालविकायाः भवता सह सम्बन्धं कल्पयितुं पथिकसार्थं सार्थ इत्युक्ते कैरवान् अहं वदामि पथिकसार्थं वैदिशगामिनम् अनुप्रविष्टः वैदिशगामिनम् इत्युक्ते विदिशा मार्गे सार्थस्य प्रयाणं विदिशा मार्गे आसीत् तस्मिन् सार्थवाहैः सार्थवाहे अनुप्रविष्टः she was इत्युक्ते तेषाम् अनुसरणं यथा करणीयं तथा कृतः तेन तथा कृतः this sartha it has been it's a very interesting thing Indian trade was carried on by carts and caravans and the caravans were well organized containing hundreds of bullock carts and the captain was called as sarthavaha and it had large provisions to maintain the caravan moving on long routes facing many difficulties such as crossing the rivers, hills and valleys. So they used to store enough food, water, pachakaha bhavanti sma, rakshakaha. If robbers or wild animals, if they were attacked by those, there were people like very strong bodyguards. They were also they used to travel. Almost it was like a small town traveling from one place to another, and it was whatever they whether it is agricultural produce, so many it was the trade that was happening, like it was like an ancient transport agency. Anantaram kalakaraha bhavanti sma, as like whole day they used to travel, nights wherever whichever place they came across they used to camp, take shelter, take rest, feed the animals, horses and other cattle and other animals. Even they used cooks were there, entertainers were there, gayakaha nartakaha. Evam sarthasya eva sartha vishaye pathamah chet sa eva अन्य जगत् भवति कथं भवति स्म सार्थ इति कर्नाटके डॉक्टर एस.एल. भैरप्प सार्थ इति कादम्बरीमपि लिखितवान् अस्ति तस्य महान् सम्मानः अपि प्राप्तः महोदयेन सार्थ इस् द caravan which travels from one place to another. अतः
this caravan was moving towards Vidisha, that Agnimitra's place. Ataha kim kritavan Sumatihi Bhaginim Kaushikim tatha Malavikam Pathika Sartham Sahapi Agatavan Pathika Sartham Vaidisha Gaminam Anupravishtaha Saha Tatra Sahapi Agatavan Malavikapi Asit Anuja Sapi Asit. Atra sthagayamah va? कोऽपि वक्तुम् इच्छति चेत् पृच्छामः, पश्यामः. सत्यम्, अनुष्टुप् तत्र. कोऽपि इच्छति वा वक्तुम्? I don't see anybody. If anybody अत्र अस्ति. देविका राणी वक्तुम् इच्छति वा? आं भगिनी, अहं पूर्वमेव एकवारं उक्तवती. अनन्तकोटि धन्यवादः भगिनी. इट्स् जस्ट् एतत् मालविका अग्निमित्रं कथा सम्यक् अस्ति, भवती सम्यक् पाठितवती. We would like to hear stories from you. कालिदास विषये कथामपि किञ्चित् वदति चेत् सम्यक् आसीत्. भवत्याः सुभाषित संस्कृतम् सुभाषितनीतिः अत्र कार्यक्रमे अपि भवती प्रतिदिनम् एकं कथां वदति, तदपि सम्यक् आसीत्. किमपि पुस्तकम् अस्ति वा, कुत्र तद् मिलति इति वदति चेत् वयमपि तदपि संस्कृतेन भवति इति वरं, पुस्तकं संस्कृतेन पठने एव तदपि वरम् अस्ति. प्रतिवर्गम् इदानीं वर्गं किञ्चित् कालमेव समाप्तं जातम् इति मन्ये. भवती प्रतिदिनम् एकं कथां वदति चेत् वरं भगिनी. अद्यापि वदति वा? तत्र न कारणम् अस्ति. तत्र तु सुभाषितसम्बद्धां कथां वदामि स्म. अत्र कालिदासस्य एतत् नाटकमेव अत्यन्त रोचकम् अस्ति. एतन्मध्ये पुनः अन्यत् किमपि न आवश्यकमेव. अतः यदा समयस्य एवं when that Anka was about to conclude, there was time, then I thought I will narrate a story. Astu pashyamah madhye kadachit वदिष्यामि तथा न. अन्य एक प्रश्नः अपि भवति भगिनी. एतत् सर्वं to enjoy and learn we have done, किन्तु परीक्षा अपि अस्ति. तादृशं एक मॉडल पेपर वा प्रश्नपत्रं कदा भविष्यति इति प्रेषयति चेत् तदपि वरं. Here I would like to tell, so far all of you have written you have attended many webinars like this, isn't it? So I know that you know the pattern of the assignment. That usually multiple choice questions, and that definitely before concluding this webinar, everything, whatever I can, I will share that type of assignment. We are not, first of all these webinars are there to enjoy Samskrita. Pratamam smarato Samskritam Samskritena tasya rasasvadanam kartum etadasti. परीक्षा तत् परीक्षा इति वक्तुमपि न इच्छामि, यतः स परीक्षा न भवति. भवन्तः अत्र एतावत् पर्यन्तं श्रुतवन्तः, तद् आधारेण MCQ वा किमपि तथा भवति. कष्टं तु किञ्चिदपि न भवति. There should be some criteria and like attendees, some have attended 1 or 2 classes. So many types are there. So just to
just to feel that you have attended this course successfully, there will be one assignment which all of you definitely can do without any problem. अतः कृपया पुनः पुनः प्रार्थयामि असाइनमेंट विषये परीक्षा इति नास्ति एव तां परीक्षा इति वक्तुमपि अहं न इच्छामि. That will be just to know the characters, a small actually those who prepare the MCQs, like my job will be difficult there. I'll be giving you 4 options, you are just picking one. अतः तद्विषये चिन्तां न करोतु. अन्येभ्यः अपि एतदेव वक्तुम् इच्छामि. Please, we are all we have reached that state where we are not scared or bothered more about exams, and we are not doing anything for the sake of marks or certificate or anything, isn't it? If you want to have that, definitely I appreciate your taking it seriously. But it's not an exam. It will be one small this thing just to test whether you are attentive to during this webinar. That's all. Please forget about all those things. Aham yad yad avashikam tat sarvam vadami. Chinta mastu. धन्यवादाः. संगीतकेभ्यन्तरे इति एका पृष्टवती अस्ति. संगीतकेभ्यन्तरे स्वः इति. संगीतकेभ्यन्तरे इत्युक्ते संगीत तस्मिन् तत्र लब्ध शिक्षे इति संगीतकलायाम् इति तथा तावदेव. अन्यत् किमपि अस्ति चेत् पश्यामः, न चेत् अस्तु. प्रश्नाः न सन्ति. यः कोऽपि अग्रे वक्तुम् इच्छति चेत् परीक्षाविषये पुनः कृपया न पृच्छन्तु. अहमपि न वदामि पुनः पुनः तद्विषये मास्तु. न चकोरा is different, chakravaka is different. Chakora is that bird. Even see chakora, chakravaka, chataka, hamsa, all these are birds specially mentioned in Sanskrit Kavya. Chakora is that bird that drinks moonlight. With each one is special. If you want, I'll tell in the next class. Bhinnaha asti. Astu samapayamaha. Sarve bhavantu sukhinah, sarve santu niramayah, sarve bhadrani pashyantu, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. आरंभे काचित् समस्या आसीत्, कृपया पुनः क्षन्तव्याः. परश्वः मिलामः. पुनः यद्यपि नाटके शृङ्गाररसः प्रधानः, अत्र भयानकरसः, करुणरसः सर्वं मध्ये मध्ये, यतः शृङ्गाररसस्य पुष्टिं कुर्वन्ति अन्ये रसाः. अस्तु.